भद्रं कर्णे शून्यां देवाः भद्रं पश्चिमाक्ष वीरजत्राः सिरैरं वैसुष्टवां स्वस्तनुभे विषेव देवैतैर्यदायुः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्वविदाः स्वस्ति न स्ताक्षो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति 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 ही ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं नृतं वस्मि सत्यं वस्मि अवत्वम् अवतारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचारम् अशिष्यम् अपश्यातात् अपुरस्तात् अवोत्तरातात् अवदक्षिणातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मय त्वम् आनन्दमयस्त्वं रममय त्वं सचिनानन्दप्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमेव विज्ञानमेवसि सर्वं दिव्यं तत्त्वो जायते सर्वं दिव्यं तैः तिष्ठति सर्वं दिव्यं तैः लमिषति सर्वं दिव्यं तैः प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्प्रदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलादारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्नि नित्यं त्वं ब्रह्म त्वं विष्णुस्तं रुद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं वर्णादिं पुरोच्चारं वर्णादिन्दरन्दरम् अनुस्वारपरतरम् अर्धन्वसितपाणेन रुत्रम् एतत् मनस्वरूपं गकारो मध्यमरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तररूपं नारदचन्दासन्धि शेषा गणेशविद्या गणरुकरऋषि निचुरगन्धेजन्धः गणपतिदेवता ॐ गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिं प्रचोदयात् एकदन्तं चतुरहस्तं पाशम् अङ्कुशधारणं रथं च वर्णं हस्ते विभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवत्सं रक्तगन्धानुलिप्ताङ्गं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकं देवं जगत्तारिणम् अच्युतम् आविर्भूतं दुष्ट्यादौ प्रकृते पुरुषात्तरम् एवं धारितियु नित्यं सयोगी योगिनां वर नमो व्रातपतये नमो गणपतये नमः पृथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विद्महे विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ भद्रं कर्णेभिः शूण्यां देवाः भद्रं पश्चिमाक्षभीरजत्राः स्थिरैरङ्गसुष्टुवां स्वसनुभिः विषेव देवैतैर्यदायुः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शांति शांति शांति।